क्षेमम् मे कमलापतिर्वितरतु श्रीवेङ्कटाद्रीश्वरः। कारुण्यामृतवारिधिस्त्रिजगताम् क्षेमम् करो वत्सलः। श्रीमद्भाष्यकृता सुबोधनिधिना रामानुजस्वामिना भक्त्या दत्तपरत्वचिह्नविलसद्बाहुर्महावैभवः। रेखारूपमनोज्ञदिव्यकलश श्रीपाञ्चजन्यध्वज ज्ञानाब्जाङ्कुशकल्पचक्रविलसत्पादारविन्दद्वयम्। लक्ष्मी दिव्यपदाम्बुजातयुगळी जाज्वल्यमानोल्लसत् लाक्षालक्षितवक्षसम् सुशरणम् श्रीवेङ्कटेशम् भजे। सद्यो जातमनोज्ञपल्लवलसत्पाण्यम्बुजाभ्याम् रमा बिभ्राणौ सभयम् तु यस्य चरणौ संवाहने। Download ShareChat.